सर्वेभ्यः स्वागतम् अष्टाध्यायीकक्षायां। किञ्चित् विलम्बः जातः अद्य प्रारम्भं कर्तुं, कृपया क्षम्यताम्। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्च ज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारञ्च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ माहेश्वराणि सूत्राणि अ इ उण् ऋ लृक् एवोङ् है औच् हयवरट् लण् न्यमगणनं जभै घढदश् जबगढदश् ख फ छ ठ थ चट थव कपै शशसर हल इति माहेश्वराणि सूत्राणि। भाग्या भगिनी, कैन यू अनम्यूट योर सेल्फ प्लीज। ओके वैष्णवी, आर यू, कैन यू अनम्यूट योर सेल्फ। गुड। यस सर। अथ प्रथमोऽध्यायः तृतीयः पादः। So we go from 41st sutra. Atha tritiya padah. So ekamsham bhagya, I'll just mute you for some time. वैष्णवी भगिनी, कृपया अद्य भवती वदतु। वेः पादविहरणे, वेः पादविहरणे, वेः पादविहरणे, प्रोपाभ्यां समर्थाभ्यां, प्रोपाभ्यां समर्थाभ्यां, प्रोपाभ्यां समर्थाभ्यां, अनुपसर्गाद्वा, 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 अपन्हवेज्ञः, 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 अकर्मकाच्च, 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 सम्प्रतिभ्यामनाध्याने, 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 भासनोपसं भाषाज्ञानयत्न विमत्युपमन्त्रणेषु वदः, भासनोपसं भाषाज्ञानयत्न विमत्युपमन्त्रणेषु वदः, भासनोपसं भाषाज्ञानयत्न विमत्युपमन्त्रणेषु वदः, व्यक्तवाचां समुच्चारणे, व्यक्तवाचां समुच्चारणे, व्यक्तवाचां समुच्चारणे,
अनोरकर्मकात्। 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 विभाषा विप्रलापे। विभाषा विप्रलापे। विभाषा विप्रलापे। अवाद ग्रहः। अवाद ग्रहः। अवाद ग्रहः। मयापि सैव दोष क्रियते। अवाद ग्रह। अवाद ग्रह। अवाद ग्रह। अवाद ग्रह। समः प्रतिज्ञाने। समः प्रतिज्ञाने। समः प्रतिज्ञाने। उदश्चरस्य कर्मकात्। उदश्चरस्य कर्मकात्। उदश्चरस्य कर्मकात्। समस्तृतीया युक्तात्। समस्तृतीया युक्तात्। समस्तृतीया युक्तात्। दानश्च सा चेत् चतुर्थ्यर्थे। दानश्च सा चेत् चतुर्थ्यर्थे। दानश्च सा चेत् चतुर्थ्यर्थे। उपाद्यमस्वकरणे। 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 न्याश्रुस्मृदृशांसनः। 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 नानोर्ज्ञः। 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 प्रत्याङ्भ्यां श्रुवः। प्रत्याङ्भ्यां श्रुवः। प्रत्याङ्भ्यां श्रुवः। शदेशितः। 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 म्रियतेर्लुङ्लिङ्गोश्च। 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 पूर्ववत्सनः। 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 आम् प्रत्ययवत्क्रियोनुप्रयोगस्य। आम् प्रत्ययवत्क्रियोनुप्रयोगस्य। आम् प्रत्ययवत्क्रियोनुप्रयोगस्य। प्रोपाभ्याम् युजेरयज्ञपात्रेषु। प्रोपाभ्याम् युजेरयज्ञपात्रेषु। प्रोपाभ्याम् युजेरयज्ञपात्रेषु। समः क्ष्णुवः। समः क्ष्णुवः। समः क्ष्णुवः। भुजोनवने। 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 नेरणौ यत्कर्मणौ चेत् सकर्तानाध्याने। नेरणौ यत्कर्मणौ चेत् सकर्तानाध्याने। नेरणौ यत्कर्म नेरणौ यत्कर्मणौ चेत् सकर्तानाध्याने। भीष्म्योर्हेतुभये। भीष्म्योहेतुभये। भीष्म्योर्हेतुभये। गृधिवञ्च्योः प्रलम्भने। गृधिवञ्च्योः प्रलम्भने। गृधिवञ्च्योः प्रलम्भने। लियस्सम्माननशालिनीकरणयोश्च। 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 लियस्सम्मानन। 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 शालिनी। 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 करणयोश्च। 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 लियस्सम्मानन शालिनीकरणयोश्च। लियस्सम्मानन शालिनीकरणयोश्च। लियस्सम्मानन शालिनीकरणयोश्च। मिथ्योपपदात् क्रियोभ्यासे। मिथ्योपपदात् क्रियोभ्यासे। मिथ्योपपदात् क्रियोभ्यासे। स्वरितञितः कर्त्रभिप्राये क्रियाफले। स्वरितञितः कर्त्रभिप्राये क्रियाफले। स्वरितञितः कर्त्रभिप्राये क्रियाफले।
तत्र नितः स्वरितज्ञितः कर्तृभिप्राये क्रियाफले स्वरितज्ञितः अपा कर्तृभिप्राये क्रियाफले अपाद्वदः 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 निचश्च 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 समुदाङ्भ्योऽयमो ग्रन्थे समुदाङ्भ्योऽयमो ग्रन्थे समुदाङ्भ्योऽयमो ग्रन्थे अनुपसर्गाज्ञः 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 एकनिमिषम् अनुपसर्गाज्ञः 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 विभाषो विभाषोपपदेन प्रतीयमाने विभाषोपपदेन प्रतीयमाने विभाषोपपदेन प्रतीयमाने शेषात् कर्तरि परस्मै पदम् शेषात् कर्तरि परस्मै पदम् शेषात् कर्तरि परस्मै पदम् अनुपराभ्यां क्रियः अनुपराभ्यां क्रियः अनुपराभ्यां क्रियः अभिप्रत्यतिभ्यः क्षिपः अभिप्रत्यतिभ्यः क्षिपः अभिप्रत्यतिभ्यः क्षिपः प्राद्वहः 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 धन्यवादः प्रथमाध्यायस्य तृतीयपादस्य सूत्राणि कोऽपि वक्तुम् इच्छति वा कृपया हस्तं प्रसारयन्तु तृतीयपाद Kalyani, Kshamyatam, please unmute yourself. Okay. Bhuvadayo dhatavah upadeshe janunasika it halantyam na vibhaktau tusmah adirgnitudavah shah pratyayasya चुटु लशक्वतद्धिते तस्य लोपः यथासङ्ख्यमनुदेशसमानां स्वरितेनाधिकारः अनुदात्तज्ञित आत्मने पदं भावकर्मणोः कर्तरिकर्मव्यतिहारे न गतिहिंसार्थेभ्यः इतरेतरान्योन्योपपदाच्च नेर्विषः विपरा परिव्ययेभ्यः क्रियः विपराभ्यां जेः आङ्गोदो नास्य विहरणे क्रीडोनुसंपरिभ्यश्च दट्स ऑल यू नो ओके क्रीडोनुसंपरिभ्यश्च 21 ओके वेरी गुड भूवादयो धातवः उपदेशे जनुनासिक इत हलन्त्यं न विभक्तौ तुस्माः आदिङिटुडवः शः प्रत्ययस्य चुटु लशक्वतद्धिते तस्य लोपः यथा सङ्ख्यमनुदेशसमानां स्वरितेनाधिकारः अनुदात्तङ्गित आत्मनेपदं भावकर्मणोः कर्तरिकर्मव्यतिहारे न गतिहिंसार्थेभ्यः
इतरेतरान्योन्योपपदाच्च निर्विशः परिव्यवेभ्यः क्रियः विपराभ्याञ्जेः आङ्गोदोनास्य विहरणे क्रीडोनुसंपरिभ्यश्च. उत्तमम्. उमा, उमा भगिनी. नमस्ते. भूवादयो दादवः उपदेशे जनुनासिकयित् हलन्त्यं न विभक्तौ तुस्माः आदिर्निटुडवः. शफ् प्रत्ययस्य चुडु लशक्वतद्धिते तस्य लोपः यथा संख्यमनुदेश समानम् स्वरितेनाधिकार अनुदात् तगित आत्मनेपदं भूवा कर्मणोः भावकर्मणोः कर्तरि कर्म व्यतिहारे न गति हिंसाद्येभ्यः इतरेतरान्योन्योपपदाश्च निर्विषग परिव्यवेभ्य क्रियः विपराभ्यां देहे आङ्गोतो नास्य विहरणे क्रीडोनुसंपरिभ्यश्च. उत्तमम्. सो मा भगिनी हेस् टोल्ड्. Anybody else who wants to tell? Excellent. So okay, if everybody has told, I just want to make an announcement today. Tomorrow we have an urgent meeting in our office, because of which I cannot take the class tomorrow. So there won't be any announcement. Normally you will get a mail from GoToWebinar that there is a class. I don't think so we'll be able to change that announcement. We have to again work with the team to get that done. Tomorrow there will be no class, just for the attendees I'm telling, in case you tomorrow there is no Ashtadhyayi and Amarakosha class. Only tomorrow, for one day, Thursday 23rd January, there is no class tomorrow. Kindly note this. We will be having the class on Friday on 24th January. Request all of you to note this. There won't be any announcement, any email sent. All the attendees, I am sure all these 56 to 60 people, these people are only coming. The other people, they don't, normally they are listening to the recordings offline. So to the set of people, I am just announcing, tomorrow there is no class. Thank you very much for attending today's class. Tomorrow it's an unavoidable circumstances. I have to attend that meeting. And there is nobody substitute to take this class, which is why I am cancelling. Apologies for the same. But at the same time, what you all can do is, instead of at home only during this time, you just half an hour you sit and practice Ashtadhyayi, and 20 minutes you practice Amarakosha. Just practice during the same time of the class. Just that I will not be present. You are practicing in front of yourself. That's all.
थैंक यू धन्यवाद.